आज आप श्री हनुमान जी के अत्यंत प्रभावशाली कर्जनाशक मंत्र का श्रवण एवं जाप करने जा रहे हैं। यह मंत्र आर्थिक संकट, ऋण बाधा और मानसिक तनाव को दूर करने में सहायक माना गया है। कृपया शांत स्थान पर बैठ जाएं, आंखें बंद करें और मन को श्री हनुमान जी के चरणों में समर्पित करें। कुछ क्षण गहरी सांस लें और प्रभु से प्रार्थना करें कि यह साधना सफल हो। हे बजरंगबली, मैं श्रद्धा और विश्वास के साथ इस मंत्र का 108 बार जाप कर रही हूँ। कृपया करके मेरे जीवन के समस्त ऋण, आर्थिक बाधाएं और चिंता के कारणों को दूर करें। मुझे सही मार्ग, शक्ति और समाधान प्रदान करें। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रुन् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋण मोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। ॐ नमो भगवते अञ्जनेयाय महाबलाय मम ऋणमोचय मोचय मम शत्रून् भञ्जय भञ्जय मम कार्यं साध्य साध्य स्वाहा। अब कुछ क्षण मौन रखें। श्री हनुमान जी की कृपा को अपने जीवन में उतरता हुआ अनुभव करें। मन में विश्वास रखें कि समाधान अवश्य मिलेगा। यह मंत्र नियमित रूप से जाप करने पर ऋण से मुक्ति, आय के नए मार्ग और मानसिक बल प्रदान करता है। विशेष रूप से मंगलवार और शनिवार को इसका जाप अत्यंत फलदायी माना गया है। हे संकट मोचन श्री हनुमान जी, आपकी कृपा के लिए कोटि कोटि धन्यवाद। हम पर अपनी अनुकंपा बनाए रखें और हमें कर्तव्य, साहस और समाधान का मार्ग दिखाएं। जय बजरंगबली।